उत्तर अमेरिका देशे टेक्सास् राज्ये डल्लास् इति नगर्यां फ्रिस्को इति स्थाने अस्ति कार्यसिद्धि हनुमान् मन्दिरम्। अत्र अस्मि अहम् अधुना। मम मातुलान्याः पुत्रः मम अनुजः श्याम् महोदयेन सह मुख्यमन्दिरं तत्र कार्यसिद्धि हनुमतः मन्दिरमस्ति। तदनन्तरं श्रीरामस्य परिवारस्य श्रीकोविल् मुख्यमन्दिरमस्ति। समीपे देवीमन्दिरमस्ति। पृष्ठे गणपतेः मन्दिरमस्ति। तदनन्तरं पृष्ठे बालकार्तिकेयः इत्युक्ते सुब्रह्मण्यं स्वामिनः मन्दिरमस्ति। अत्र शिवस्य दत्तात्रेयस्य मन्दिरमपि अस्ति। एतादृशम् अस्ति मन्दिरस्य अन्तः। मुख्यदेवस्य उपदेवतानां प्रतिष्ठाः। समीपे अत्र वेङ्कटेश्वरमन्दिरम् अग्रे भवति। एतस्य कृते अत्र निर्माणकार्यम् आरम्भः जातः इति अहं पठितवान्। अस्मिन् वर्षे 25-द्विसहस्रतमे वर्षे कुम्भाभिषेकं भवति। मन्दिरनिर्माणस्य कार्यम् अग्रे भवति। तत्र वेङ्कटेश्वर बालाजी मन्दिरमपि अग्रे भवति इति अहं पठितवान्। मन्दिरस्य स्थापनां कृतवान् पूज्य गणपति सच्चिदानन्द स्वामिनः एव अत्र मन्दिरस्य स्थापनां कृतवान्। तस्य छायाचित्रम् अत्र अस्ति एव। सः मैसूरुतः, तस्य आश्रमं मैसूरुमध्ये अस्ति। सः एव अत्र सर्वेषां सहायं स्वीकृत्य अत्र बृहत् मन्दिरम् $11 मिलियन् मन्दिरस्य तस्मिन् समये व्ययः जातः। 27-द्विसहस्रतमे वर्षे मन्दिरस्य कार्यस्य आरम्भः जातः इति अत्र लिखितमस्ति। तदनन्तरं 15-द्विसहस्रतमे वर्षे मन्दिरस्य आरम्भः जातः। तदनन्तरं मन्दिरस्य राजगोपुरनिर्माणं तद् बहिः अस्ति। तदनन्तरम् अहं दर्शयामि। तत्र राजगोपुरमन्दिरस्य निर्माणं तदनन्तरम् अभवत्। 270 फीट् दीर्घमस्ति राजगोपुरं। तस्य आरम्भः निर्माणकार्यम् अभवत् 90-द्विसहस्रतमे वर्षे 2019 मध्ये। अत्र फ्रिस्को इति स्थाने अस्ति मन्दिरं। बहवः जनाः अद्य तु 25-द्विसहस्रतमस्य वर्षस्य फेब्रुवरी मासस्य 20 दिनाङ्कः। अत्र पश्यतु, सम्मर्दः तु अस्ति एव इति महतः सन्तोषस्य विषयमेव। अमेरिका मध्ये जनाः भानुवासरे मन्दिरदर्शनं कर्तुम् आगतवन्तः इति महतः आनन्दस्य विषयमेव। बहवः बालकाः अत्र मन्दिरे तु बहूनि कार्याणि प्रचलन्तः सन्ति। भाषापठनकक्ष्याः सन्ति। गुर्जरभाषायाः, मराठीभाषायाः, हिन्दीभाषायाः, तमिळ्भाषायाः, विशेषतया तेलुगुभाषायाः अपि। तदनन्तरं मन्दिरे कर्णाटकसङ्गीतपाठनं भवति, नृत्यपाठनं भवति। एतत् सर्वम् अत्र लिखितमस्ति। As I said before, when I went yesterday to the Swaminarayan temple, a mandir is a place of celebration, a mandir is a place of community building, a mandir is a place of worship, and a mandir is a place of beauty.
So it is amazing to see people in the United States of America, the Indian community, the Indian fraternity. They have come here and with all their savings they're trying to keep the tradition and culture alive of our country by constructing temples, and very, very grand temples. So this temple is also a very grand temple. I've come with Shyam, who is my cousin, my paternal cousin, and we have come to this temple, and it's just an amazing scene on a Sunday afternoon. अग्रे नवग्रह विग्रहाः अपि सन्ति, तत्रापि अहं गच्छन् अस्मि. कार्यसिद्धि हनुमान् मन्दिरम् इति मन्दिरस्य नाम अहं पूर्वमपि उक्तवान्. अग्रे नवग्रहविग्रहाः अपि सन्ति. कार्यसिद्धि हनुमान् मन्दिरस्य पुरतः एव ध्वजस्तम्भः अस्ति, राजगोपुरमस्ति. राजगोपुरम् अहं पूर्वमपि उक्तवान्. राजगोपुरं तु 1920-तमे वर्षे एतस्य निर्माणम् अभवत्. 900 स्क्वयर् फीट् विस्तीर्णम् अस्ति एतस्य राजगोपुरस्य. एतादृशं सम्यक् दृश्यमेव पश्यतु. मन्दिरस्य पुरतः एतादृशं सम्यक् दृश्यानि एव. भारतीयशिल्पकला चातुर्यम् अत्र ते दर्शयन्ति एव. कार् पार्किङ्ग् कृते वाहनस्थापनाय बहु सम्यक् रीत्या तत्र स्थानमपि अस्ति. एतादृशं सम्यक् व्यवस्था एव मन्दिरस्य. फ्रिस्को मध्ये कार्यसिद्धि हनुमान् मन्दिरतः प्रसादः.